ॐ श्रीपरमात्मने नमः अथ द्वादशोऽध्यायः भक्तियोगः अर्जुन उवाच म् सततयुक्ताय एवम् सततयुक्ताय भक्तास्त्वाम् पर्युपासते भक्तास्त्वाम् पर्युपासते ये चाप्यक्षरमव्यक्तम् ये चाप्यक्षरमव्यक्तम् तेषां के योग वित्तमाः के योगवित्तमाः श्रीभगवानुवाच मय्या वेश्यमनो ये माम् मय्यावेश्य मनो ये माम् नित्ययुक्ता उपासते नित्ययुक्ता उपासते श्रद्धया परयोपेताः श्रद्धया परयोपेताः ते मे युक्ततमामताः ते मे युक्ततमा मताः ये त्वक्षरम ये त्वक्षरम अव्यक्तं पर्युपासते अव्यक्तं पर्युपासते सर्वत्र गम चिन्त्यञ्च सर्वत्र गम चिन्त्यञ्च कूटस्थमचलम् ध्रुवम् कूटस्थमचलं ध्रुवम् सन्नियं येन्द्रियग्रामं सन्नियं येन्द्रियग्रामं सर्वत्र समबुद्धयः सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्त चेतसाम् अव्यक्तासक्त चेतसाम् अव्यक्ता हि गतिर्दुःखम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन अनन्येनैव योगेन माम् ध्यायन्त उपासते माम् ध्यायन्त उपासते तेषामहम् समुद्धर्त तेषामहम् समुद्धर्ता मृत्यु संसार सागरात् भवामि न चिरात् पार्थ भवामि न चिरा पार्थ मय्यावेशित चेतसाम् मय्यावेशित चेतसाम् मय्येव मन आधत्स्व मय्येव मन आधत्स्व मयि बुद्धिम् निवेशय मयि बुद्धिम् निवेशय निवसिष्यसि मय्येव निवसिष्यसि मय्येव अत ऊर्ध्वम् न संशयः अत ऊर्ध्वम् न संशयः अथ चित्तम् समाधा आत्मं अचित्तम समाधातुं नशक्नोषि मय स्थिरं नशक्नोषि अभ्यास योगेन ततः अभ्यास योगेन ततः मामिच्छाप्तुम धनंजय अभ्यासेष्य समर्थोसि अभ्यासेष्य समर्थोसि मत कर्म परमो भव मत कर्म परमो